ओम प्रजापति स्त्रियां यशः मुष्कयोरजधात्सवं कामस्य तृप्तिमानन्दं तस्याग्ने भागदेहमा मोदः प्रमोद आनन्दः मुष्कयोर्निहितस्सवः तृप्येव कामस्य तृप्याणि दक्षिणानां प्रतिग्रहे मनसश्चित्तमाकोटिं पादः सत्यमसेमहे पशूनां रूपमन्नस्य यशश्रीश्रयतां मयि यथाहमस्या तृप्तस्त्रियै पुमान् यथास्ते तृप्यते भुंसि प्रिये प्रिया एवं भगस्य तृप्याणि यज्ञस्य काम्यः प्रियः ददामीत्यग्निर्वदते हन्ते वायुरादत् हन्ते सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत् सत्यमाभरन् यशो यज्ञस्य दक्षिणा साम्राज्यं भोज्यं स्वाराज्यं वै